त्रिदलं त्रिगुणाकारं त्रिनेत्रं च त्रियायुधं त्रिजन्मपापसंहारम् एकबिल्वं शिवार्पणम्। त्रिशाखै बिल्वपत्रैश्च अच्छिद्रै कोमलैः शुभैः तव पूजां करिष्यामि एकबिल्वं शिवार्पणम्। दर्शनं बिल्ववृक्षस्य स्पर्शनं पापनाशनम् अघोरपापसंहारम् एकबिल्वं शिवार्पणम्। सालग्रामेषु विप्रेषु तटाके वनकूपय यज्ञकोटि सहस्राणाम् एकबिल्वं शिवार्पणम्। दन्तिकोटि सहस्रेषु अश्वमेधाशतानि च कोटिकन्याप्रदानेन एकबिल्वं शिवार्पणम्। एकं च बिल्वपत्रं च कोटियज्ञफलं लभेत् महादेवस्य पूजार्थम् एकबिल्वं शिवार्पणम्। काशीक्षेत्रनिवासं च कालभैरवदर्शनम् गयाप्रयागौ दृष्ट्या च एकबिल्वं शिवार्पणम्। उमया सह देवेशं वाहनं नन्दिशङ्करम् मुच्यते सर्वपापेभ्यो एकबिल्वं शिवार्पणम्। बिल्वाष्टकमिदं पुण्यं यः पठेत् शिवसन्निधौ शिवलोकमवाप्नोति शिवेन सह मोदते। इति श्रीमत् शङ्कराचार्य विरचित శ్రీబిల్వాష్టకం. మీకు గనుక మా ఛానల్ నచ్చినట్లయితే లైక్ చేయండి, సబ్స్క్రైబ్ చేయండి, కమెంట్ చేయండి, షేర్ చేయండి. అలాగే ఈ వీడియో ఎలా ఉందో చూసి కమెంట్ రూపంలో తెలియజేయండి.